हस्ते नैकेन पद्मं शितमंशु सुखं पुस्तकंजापरेण भाषा बुंदेन्दु शंख स्फटिकमणि निभा भासमाना समाना सामे वाग्देवतेयं निशोदने सर्वदा सुप्रसन्ना गुरु ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नारायण समारंभां व्यास शंकर मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। ओम तच्छम योरावणीमहे गातुं यज्ञाय गातुं यज्ञपदे दैवे स्वस्तिरत्नः स्वस्तिर्मानुषेभ्यः वोत्तजगातुभेर्यं चन्दो अर्धचतुर्पदे चतुष्पदे। ओम शांति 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 सहस्रदेवताभुजः सहस्रात् सहस्रात् ओम विश्वतो भूत्वा अत्यनश्वप्रसाङ्गुणं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यं महिमा अतो जायागुश्चबोधः पालो भूतानि त्रिपादस्यामृतमिः त्रिपादोत्तमदैपुरुषः पादो भवात्मनः ततो विश्वज्ञक्रामतो सदासनानयः तस्मात् विराजायत विराजो अधिपुरुषः स जातो अचरिष्यता पश्चात् भूतमतोपतः यत्पुरुषेण देवायज्ञमतन्मता वसन्तो अस्यासीदाज्यं ग्रीष्म यत्म शरद्धभिः सप्तास्यासन् परिदेहाः अग्रेसप्तसमिधकृताः देवायज्ञं तमाः अभद्रं पुरुषं वसुं तं यज्ञं परिषत् प्रोक्षन्नो पुरुषं जातमकृतः तेन देवाय जनता साध्याभ्येच्छे तस्मात् यज्ञासंकृतः समृद्धं पुरुषराज्यं पशुपतिताग्रेवायुर्यान्नो आरण्यान् ग्राम्याचे तस्मात् यज्ञा सर्वोधः रजस्तामानिग्रे चब्दागं सीग्रे तस्मात् तस्मादस्वाजायन्त ये जो भयान्ततः गावो हरितिरे तस्मात् जाता अजावयः यत्पुरुषं यदर्भोताकदां यकल्पयन् मुखं यमस्य बाहु गावुरु पादा उच्यते ब्राह्मणो शमुखमासीत् बाहु राजन्यकृतः ऊरोदरस्य द्वैषः पद्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रस्याग्निश्च प्राणात् वायुरजायत नाभ्या आसीत् अन्तरिक्षं शेषोऽद्यौ समोन्मता पद्यां भूमिर्दिश सुरत्रात् तदाभागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं चतुर्वारे सर्वाणि रूपाणि विचिन्त्यः नामानि कृत्वा वन्दनाये दाता पुरस्ताद्यं जाजहार शक्रपरिविद्वामरिशतस्रः तमेव विद्वामते भोगे नान्यपन्थायनाय विद्यते यज्ञेन यज्ञमैकदेवाः तानि धर्माणि प्रथमानि आसन् तेनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः देवाः अद्य सम्बोध पृथिवे रथाज्ञा विश्वकर्मणः समवर्तताति तस्य स्पष्टामेतोपमेति तत्पुरुषस्य विश्वमायानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तपसपरस्तात् तमेवं विद्वान् अमृते भवति नान्यः पन्था विद्यते नाय प्रजापतिश्चन्द्रगर्भेऽन्तः अजायमानो बहुधा विजायते दशजाता पर्यायोनिम् हरिचेनां पदमिच्छन्ति वेदः यो देवेभ्यः भवति यो देवानां पूर्वजः पूर्वो यो देवेभ्यो जातः नमो ध्याय ब्राह्मणे अर्यं ब्राह्मं जनयन्तः देवाग्रे तद्ब्रह्मन् यत्वयं ब्राह्मणो दश देवास्तुमसे प्रीच्यते लक्ष्मीचपत्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ यात्तुं नित्यं मनीषाः अमं मनीषाः सर्वं मनीषाः तच्छं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदे दैवे स्वस्तिरत्नः स्वस्तिर्मानुषेभ्यः वोत्तजगातुभेर्यं चन्दोऽस्तुपदे शब्दचतुष्पदे ओम शांति शांति शांतिः। ఎందరో మహానుభావులు అందరికీ వందనాలు. మా భీష్మాచార్య వారికి ప్రత్యేకించి వందనాలు. ఎందుకంటే వయసులో ప్రత్యేకంగా దాంట్లో భక్త్యావేశం సమర్పయామి అన్నట్టుగా దాంట్లో వచ్చి చూస్తున్నారంటే అందరికంటే కాస్త ఎక్కువ అనమాట అందరికీ. సరే ఇవాళ
శివాయ విష్ణు రూపాయ శివరూపాయ విష్ణువే శివ శివమే విష్ణు విష్ణు శివమే శివ అన్నట్టుగా శివుడు నువ్వు రాకపోతే తంతానన్నాడండి నిన్న. అందుకోసం నీ శివరూపాన్ని తలుచుకుని ఇవ్వాలి. ఆ పనున్నా కానీ నేను నిత్యం ఏదో నాకు కొద్దిగా అనివార్య కారణాలైనటువంటి ఏవో ఆధ్యాత్మిక చింతలు ఇంటి దగ్గర కూడా ఉన్నాయి.